अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। क्वाड इति समूहवर्तिदेशानां विदेशमन्त्रिणाम् उपवेशने सम्मिलितः डॉ एस जयशंकरः स्वतन्त्रस्य मुक्तस्य समृद्धस्य च हिन्दप्रशान्तक्षेत्रस्य विविधायामेषु अभवत् चर्चा। तुर्कीय देशस्य स्की रिसोर्ट इत्याख्ये विश्रान्तिनिलये जाते दाहे मृतकानां संख्या समेध्य अभवत् 670। व्रणितानां संख्या इतोपि वर्धेत इत्येषास्ति आशंका। दिल्ली निर्वाचनाय प्रचारक्रमः तीव्रीभूतः। प्रधानमन्त्री मोदी भाजपादलस्य बूथ इति मतदातृकेन्द्रवर्ति कार्यकर्तॄन् श्रावयेत् विजयमन्त्रम्। आप कांग्रेस दलयोः प्रचारः प्रवर्तमानः। प्रयागराजे महाकुंभक्षेत्रे अद्य भवेत् योगी मन्त्रिमण्डलीयम् उपवेशनम्। मन्त्रिणः अपि संगमे कुर्युः पवित्रम् अवगाहनम्। अनेके प्रस्तावाः भवेयुः स्वीकृताः। क्रिकेट क्रीडायां भारत इंग्लैंड दलयोः मिथः प्रथमा 20-20 स्पर्धा अद्य कोलकातायाः ईडन गार्डन इत्यत्र भवेत् स्पर्धा। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अथ च भारतीय जनता पार्टी इति दलस्य वरिष्ठः नेता दिल्ली विधानसभा निर्वाचन प्रचाराभियानान्तर्गतम् अद्य नमो ऐप इति तन्त्रांशमाध्यमेन मतदातृकेन्द्रस्तरीय कार्यकर्तृभिः साकं संवादं कुर्यात्। मेरा बूथ सबसे मजबूत इत्याख्ये कार्यक्रमे कार्यकर्तृभ्यः स्वीयं स्वीयं मतदातृकेन्द्रं सुदृढं कर्तुं सन्देशः प्रदास्यति असौ। नमो ऐप इति तन्त्रांशस्य राष्ट्रीयः समन्वयकः भाजपा नेता च कुलजीत सिंह चहलः संसूचितवान् यत् प्रधानमन्त्री मोदी अद्य मध्याह्ने 1 दलस्य बूथ इत्येतत् स्तरीय कार्यकर्तॄन् सम्बोधयेत्। ध्यानास्पदमस्ति यत् मेरा बूथ सबसे मजबूत इत्येतस्मिन् संवादकार्यक्रमे दिल्ल्याः समेषां 56,200 संख्याकानां नगरनिगमक्षेत्राणां 33,13,000 मतदातृकेन्द्राणां कार्यकर्तारः साक्षात् दृश्यश्रव्यमाध्यमेन अनेन प्रधानमन्त्रिणः मोदिनः सन्देशं शृणुयुः इति। संयुक्तराज्यामेरिकायाः राजधान्यां वाशिंग्टन नगरे क्वाड समूहस्य विदेशमन्त्रिणाम् उपवेशने विदेशमन्त्री डॉ एस जयशंकरः सहभागं कृतवान्। अस्य उपवेशनस्य आतिथ्यं संयुक्तराज्यामेरिकादेशीयेन नूतनविदेशसचिवेन मार्को रूबियो इत्यनेन विहितम्। अवधेयं यत् डोनाल्ड ट्रम्प इत्यस्य द्वितीयकार्यकालस्य द्वितीये दिने समायोजितम् इदम् उपवेशनं महत्त्वपूर्णं ख्यापितं गतम्। अस्य उपवेशनस्य विषये संसूचयन् डॉ एस जयशंकरः एक्स इत्याख्ये सामाजिकसञ्चारपटले लिखितवान् यत् इदं महत्त्वपूर्णं वर्तते यत् ट्रम्प प्रशासनस्य सृष्टे सति कतिपयानां होराणाम् अनन्तरमेव क्वाड इति समूहस्य उपवेशनं समुनुष्ठितं गतम्। इदं हि स्वीयसदस्यदेशानां विदेशनीतौ अस्य प्राथमिकतां प्रदर्शयति। अनेन सहैव डॉ एस जयशंकरः संयुक्तराज्यामेरिकायाः विदेशसचिवाय मार्को रूबियो इत्येतस्मै धन्यवादमपि ज्ञापितवान्। गरियाबंद हिंस्र संघर्षमालक्ष्य छत्तीसगढ़ राज्यस्य मुख्यमंत्री विष्णुदेवसायः अवदत् यत् अस्माकं प्रशासनं नक्सलवादं समापयितुं कार्यरतमस्ति। वयं प्रधानमन्त्रिणः संकल्पं पूरयाम। अथ 26-2000 मार्च मासस्य 31 दिनं यावत् नक्सलवादं समूलं नाशयाम इति। गरियाबंद जिले के मैनपुर थाना के अंतर्गत कुल्हाड़ी घाट में माओवादियों के साथ हमारे सुरक्षा बलों का मुठभेड़ हुई है और अभी तक 1 दर्जन से अधिक माओवादियों के मारे जाने की सूचना मिली है और 1 हफ्ते के अंदर ही ये 2 बड़ी मुठभेड़ नक्सलियों के साथ हुई है और हमारे जवानों को भारी सफलता मिली है और हमारी सरकार नक्सलवाद के ताबूत पर आखिरी कील ठोकने का काम कर रही है। हमारे देश के यशस्वी प्रधानमंत्री और आदरणीय गृह मंत्री जी का जो संकल्प है उसका पूरा करेंगे और मैं
हमारे सुरक्षा बल के जवानों की इस अदम्य साहस को नमन करता हूं और उनकी मैं भूरी भूरी प्रशंसा करता हूं। दिल्ली विधानसभा निर्वाचनक्रमे राजनीतिकः संघर्षः अतिमात्रं वर्धमानः अस्ति। भाजपादलेन तावत् तद्दलस्य सङ्कल्पपत्रस्य द्वितीयः भागः अपि गतदिने प्रकाशितः। भाजपादलस्य सङ्कल्पपत्रस्य प्रथमे भागे महिलावर्गम् आलक्ष्य योजनाः प्रामुख्येन आसन्, अपरतः द्वितीये भागे युवानः केन्द्रे स्थापिताः सन्ति। अनुरागसिंहठाकुरः सङ्कल्पपत्रं प्रकाशयन् अवदत् यत् दिल्ल्यां भाजपा प्रशासने निर्मिते सति युवभ्यः विशेषकार्याणि करिष्यन्ते। प्राशासनिकसेवानाम् अथ अन्यप्रतियोगिपरीक्षाणां सिद्धतायै 15,000,000 सहायताराशिः युवभ्यः प्रदास्यते इति। 15 मिनट की बारिश में सीवरेज भर जाते हैं। ये जो झीलों की नगरी बनाना चाहते हैं तो झीलें यहाँ पे उत्पन्न हो जाती हैं और हमारे सिविल सर्विस के जाने वाले जो हमारे ऐसे अभ्यर्थी थे उनकी डूबकर मौत हो जाती है। ये दिया है आपदा की दिल्ली की सरकार ने। लेकिन अब हम दिल्ली के युवाओं के लिए राज्य की विभिन्न प्रतियोगी परीक्षाओं की तैयारी में उनको सक्षम बनाने के लिए एक मुश्त 15,000 रुपए की वित्तीय सहायता प्रदान करेंगे ताकि वो प्रतियोगी परीक्षाओं के लिए अच्छी तैयारी कर सकें, उनके माँ बाप पर कोई बोझ ना बने, हमारे दिल्ली के युवा शानदार रिजल्ट दे सकें और परीक्षा केंद्र की यात्रा की लागत भी और आवेदन शुल्क की 2 अटेम्प्ट तक प्रतिपूर्ति हमारी भारतीय जनता पार्टी की सरकार करेगी। आप इत्येतस्य दलस्य राष्ट्रीयः संयोजकः अरविन्द केजरीवालः भाजपेति दलम् आलक्ष्य वाक्प्रहारं कृतवान्। असौ उक्तवान् यत् दिल्ल्यां वयं शिक्षां निःशुल्कं कृतवन्तः। केजरीवालः आक्षिप्तवान् यदि भाजपेति दलं प्रशासनं दिल्ल्यां प्राप्नुयात् तर्हि अत्र निःशुल्कं शिक्षाक्रमः स्थगितः भवेत्। दिल्ली में हम लोगों ने शिक्षा मुफ्त कर दी। एक एक गरीब के बच्चे के लिए 18 लाख बच्चों के लिए शानदार शिक्षा का इंतजाम किया। अगर ये लोग आ गए तो मुफ्त शिक्षा बंद कर देंगे। इंडियन स्टेट इत्येतत् विरुद्ध्य युध्यमानाः वयम् इति अचिरमेव प्रदत्तं स्वीयं वक्तव्यमालक्ष्य लोकसभायां विपक्षनेता राहुल गान्धिः सङ्कटापन्नः दृश्यते। प्रकरणे एतस्मिन् राहुल गान्धिं विरुद्ध्य असमराज्ये एका प्राथमिकी पञ्जीकारिता अस्ति। प्राथमिकी इयं गुवाहाट्याः पानबजार इति आरक्षिस्थानके एकेन अधिवक्त्रा मनजीत चेतिया इत्येतेन पञ्जीकारिता अस्ति। मनजीतः कथितवान् यत् विपक्षनेत्रा प्रदत्तम् एतत् वक्तव्यं न खलु युक्तियुक्तम्। I have filed a FIR against Rahul Gandhi because he made a statement that he is fighting against the Indian state itself. That statement made by a leader of opposition is not at all sensible, and inside instigate the people to wage against Indian state is not at all permissible in the eye of law. And being an advocate and responsible citizen, I have filed this FIR before the Panbazar police station, and FIR was accordingly registered under section 152, 197D of BNS, and law will take its own course. उत्तरप्रदेशस्य मुख्यमन्त्रिणः योगिनः आदित्यनाथस्य अध्यक्षतायाम् अद्य प्रयागराजे विशिष्टं राज्यमन्त्रिमण्डलीयम् उपवेशनं भवेत्। उपवेशनानन्तरं मुख्यमन्त्रिणं योगी आदित्यनाथं समेत्य सम्पूर्णमपि मन्त्रिमण्डलं त्रिवेण्यां पुण्यावगाहनपूर्वकं पवित्रस्नानं कुर्यात्। महाकुम्भनगरस्य पवित्रभूम्यां सम्पत्स्यमाने अस्मिन् मन्त्रिमण्डलीयोपवेशने अनेके महत्त्वपूर्णाः निर्णयाः स्वीकरिष्यन्ते इति आशास्यते। उपवेशनमिदं नैनी इत्यस्य अरैलस्थिते त्रिवेणीसङ्कुले मध्याह्ने 12 वादने समारभेत। स्विट्जरलैंड देशस्य दावोस नगरे भारतीयोद्योग परिसंघस्य सत्रे आन्ध्रप्रदेशस्य मुख्यमंत्री चंद्रबाबू नायडू इत्यसौ सहभागम् अकरोत्। असौ निर्धनता, भोजनाभावः प्रभृति विविधान् सामाजिकविषयान् दूरीकर्तुं P4 मॉडल इति आदर्शं स्वीकर्तुं स्वीयं मतम् उपस्थापयत्। P4
पब्लिक प्राइवेट पीपल पार्टनरशिप मॉडल अर्थात सार्वजनिक क्षेत्रं निजक्षेत्रं जनता जनसहभागश्चेति आदर्शः अस्मिन् समाविष्टं यद्धि सामाजिकार्थिकपरिष्कारार्थं महत्वपूर्णं मन्यते। कार्यक्रमे चंद्रबाबू नायडू मुख्य कार्यपालकाधिकारिभिः सह सम्भूय प्रतिस्पर्धासु वैश्विक नेतृत्वकेन्द्रस्य स्थापनायै अपि उद्घुष्टवान्। भारतस्य लोकतन्त्रं दृढयितुं भारतीयप्रैषविभागस्य महत्वपूर्णा भूमिका अस्ति। एतदवलम्ब्य नवदिल्ल्यां भारतीयप्रैषविभागेन संविधानस्य 75तमः वर्षः आचरितः। एतस्मिन् अवसरे प्रैषविभागद्वारा प्रदर्शनी आयोजिता, यस्यां 75 वर्षेषु प्रैषविभागीयाः सेवाः अथ प्रैषचिटिकाः च प्रदर्शिताः। भारतीयप्रैषविभागेन एतस्मिन् अवसरे महापुरुषेभ्यः समर्पितानां प्रैषचिटिकानाम् अपि प्रदर्शनं कृतं, यासु महात्मगान्धेः, बाबासाहेब भीमराव अम्बेडकरस्य, दुर्गाबाई देशमुख इत्येतस्याः अन्येषां महापुरुषाणाम् अथ संविधानस्य महत्वपूर्णतथ्यानां च प्रदर्शनं समन्वितमस्ति। केन्द्रीय राज्यमन्त्री चन्द्रशेखरः पेमासानी प्रदर्शनीम् अवलोकितवान् अथ कार्यक्रमे समागतैः छात्रैः सह संवादमपि कृतवान्। तुर्कीयदेशस्य स्की रिसॉर्ट इत्याख्ये विश्रान्तिनिलये अग्निकाण्डं जातमासीत्। तत्र मृतकानां संख्या समेध्य 76 अभवत् इति सूच्यमानमस्ति। व्रणितानां संख्या इतोपि वर्धेत इत्येतदपि आशङ्क्यमानमस्ति। एतावता व्रणितानां संख्या 50 सूच्यमाना अस्ति इति। संयुक्तराज्य अमेरिकायाः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ शपथवचनस्य स्वीकृतेः अनन्तरं प्रायः 80 संख्याकान् कार्यकार्यादेशान् हस्ताक्षरैः प्रामाणयत्। असौ एकं बृहन्निर्णयं स्वीकुर्वन् तद्देशं विश्वस्वास्थ्यसङ्घटनात् बहिः निष्कासनसम्बद्धे आदेशे अपि हस्ताक्षरम् अकरोत्। अस्य आशयः वर्तते यत् संयुक्तराज्य अमेरिका 12 मासान्तराले विश्वस्वास्थ्यसङ्घटनात् आत्मानं पृथक् करिष्यति, अपि च एतस्य कार्यानुष्ठानाय सर्वविधवित्तीयसहयोगमपि अवरोत्स्यति। क्रिकेट क्रीडायां भारत इंग्लैंड दलयोः मिथः प्रथमा 20-20 स्पर्धा अद्य कोलकातायाः ईडन गार्डन क्रीडाङ्गणे भवेत्। भारतीयं दलं सूर्यकुमार यादवस्य नेतृत्वे विजयार्थं सन्नद्धमस्ति। उभयोः दलयोः मिथः तिस्रः 20-20 क्रीडाः स्पर्धाः भवेयुः इति। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।